निज शक्तिभिर उद्धृतातेति उभयत्र सहितुः स्वस्य असाधारण सामर्थ्यम उद्धृता हरयोन उभयत्रापि प्रतिबंधकाभावो भगवत् शक्तेव सिद्ध ननु तथापि स्वस्य दोषजननेन परोपकार सिद्ध्यति धर्मरक्षायां तु एक एव दोषिति चेत् तत्र न एतावेति स्वस्य नमनमात्रं न दोष नम्नां नमनमिति व्युत्पत्ते नम्रभावो हीनानाम् एव हीना तु बोधक उत्कृष्टानां तु भारसूचकयोः ये महाभारवन्तो भवन्ति ते नम्रा भवन्ति अतो नम्रत्वं वा न एकान्ततो दोषरूपं गुणरूपं वा अतः महत्त्वं सिद्धमिति हिना आमनति कौतुकार्थं भवति अभिनय रूपत्वात् सा एव हि रसजनक महत्त्वमा अधिपतेति मतेति हर्षे स्वस्ति सन्मानानां परिज्ञानं विश्वमूर्तो इत्यपि महात्मा विश्वमयो विभर्ति सही लोके भाराकान्तेव नम्रो भवति अन्यथा लोका भर्तुभारं न ज्ञाति अतो नमनस्य प्रयोजनं दयं लोके स्वस्य भक्तृत्व ज्ञानं स्वार्थतो विनोदः अवनतस्य स्व अवनति रूप पदार्थ ते विनोदिति संबंध अनेन दोष परिवृत एवं पूर्ण अंतःकरण भूत्वा भगवता ये दंड स्थापित तथापि अभिप्राय परिज्ञानं स्वापराधं दूरीकुर्वन्ति यं वा अनयोर आम अधीश भवान् विधत्ते वृत्तिं नो वा तदनुमन्महे निर्विलेकम् अस्मासु वा या उचितो धियतां सदण्डो येन अनागशो वयम् उक्षमहि किल्वशेन हे अधीश अस्माकं तयो च अधिकेशत्वं नाम वेदयुक्तान् अपेक्षापि वेदादीनां नियमकत्वं वा अतः ये अस्मत् उक्त प्रयोजकम् अनयोर भवान् वृत्तिं यं वा दमं विद्यते तद् अनुमन्महि वृत्ति जीविका द्वारे स्थित्वा सर्वेषां निवारणं कर्तुं तदा निवारिता स्वप्रवेशार्थं स्वकीयं धनं धर्मं वा दास्यति इति वृत्तिदानं स्वयं वा द्वारे परिपालनं करोति इति स्वतन्त्रतया वा वृत्तिदानम् अस्मादुक्तो वा दण्डो अन्यो वा हमेव दण्डं भवान् विधत्ते तम् अनुमन्महि भवद् इच्छा अन्तरम् अस्माभिरपि स्वक्रियत इति अनुमानति एतदपि न अनुरोधात् किन्तु निर्विलेकं स्वस्य अपराधात् दण्डश्चेत् तदपि अंगीक्रियत इत्याहो अस्मास्वलिति वेति उभयात्मानादरे संकोचो न करते हुए अभिप्रायणाहु यह उपचितेति धियतां सदण्डेति इदानीं वाक्यमात्रमुक्त्वा अनेन सफलं सम्पादनीयमिति न किन्तु इदानीमेव सदण्डो अस्मासु स्थापनीयः अथवा स एव वा दण्डो जन्मत्रयात्मको अस्मासु स्थापनीयः ततः स्वस्य अपराधमहो येन कारेण अनागसो निरपराधो वयं किल्व विशेष आयुक्षमहि योजितवन्तः स दण्डः स एव उभयेषां जन्मत्रयमिति अस्मासु इति पक्षे तेषां दण्डोऽस्तु न एवं सर्वभावेन भगवतो महात्म्यं निरूपितम् भगवान् तु शापाद्धृता इति तान् ज्ञात्वा शापं स्वीकृतवान् इत्याह एताविति एतो सुरतराया गतिं पदिपद्म सद्य संरम्भं सम्भूत समाज अनुबद्ध योगो भूय सकाशत उपायास्त आसु यो वा शापो मयेव निहित ततवेत विप्रा श्लोक 26 सूर्यकर गतिं दैत्यत्वं राक्षसत्वं मनुष्यत्वं च इतरेतरं समानेन भवति इति अनुमानमयो देवतुल्यत्वं तत्राह प्रजापत्या इति अत्र निरूपितम् राक्षसापि बीजपराक्राभ्यां देवतुल्यमिति यक्षादयस्तु न स्वतन्त्र कुबेरस्तु देवेव अतः त्रिविधामेव सुरेतरो गतिं पदिपद्म सद्य एव भूयो मम अन्तिकम् उपायास्यत यो वा युष्माभिः दत्तशापः स मयैव निहित इति तदेवेत निमित्तमिति च पाठे नित्यमैव स्थितम् विप्रायति अदीर्घदर्शित्वं ननु सुरेतर गति प्राप्तो शीघ्रं कथं भवति इति समीपमागमनं ततश्च जन्म कर्मणां भोक्तव्यादिति आशंक्यः संरम्भं सम्भूत समाज अनुबद्ध योगाविति
क्रोध संवरणेन सम्यक् भूतो न समाधि तेन अनुबद्ध योगः योगेन सर्व पाप क्षयेति पुरमेव वचामि भूय सकाश उपास्यत इति साम्पान्तो परिमित सापदानं मत्कृतं शापम् इति अत्रैव निर्भयार्थम् एवं आगतानां मुनीनां सर्व दुःखं दूरीकरणम् उक्तम् इदानीं सर्वेषां यथायथं प्रतिगमनमाह अचेति तदप्रथम योगिनां प्रतिगमनं द्वाभ्यमः कुत करिष्यमाणं प्रमेयाभेदेन अथ ते मुनयो दृष्टा नैनानन्दभाजनं वैकुण्ठं तदधिष्ठानं विकुण्ठं च स्वयं प्रभु अथेति पुनः ते स्वभावं प्राप्त अथ मुनय असया निष्ठा तस्य सएव गुणः येऽपि दोषः तदन्तरेव भगवन्तं पश्यन्ति न बहिर्दर्शनं च उपकारीति प्रतिजन्म बहिर्दर्शन एको गुण जातीत्यः नैनानन्दभाजनमिति इन्द्रियाणि परमैश्वर्यं सम्बन्धात् सुखं पंचदा विभज्य रूपादिभेदेन तमानन्द अनुभवन्ति करणात्वात् जीवस्यापि सुखजनकानि अयं च भगवान् आनन्दमूर्ति लावण्यपुर इति नैनानन्दभाजनम् तद्भाजनं द्वयमपि वैकुण्ठं तदधिष्ठानं विकुण्ठं च इति अनुभवो तुल्यतया नैनानन्दभाजनत्वं कथम् उच्यते ततः स्वयं प्रभु इति लोक स्वयमेव वैकुण्ठो अपि स्वयं तथापि प्रभुत्वेन भगवत्पूर्णेन लोकत्वेन तस्मात् अक्षरस्य भगवत्वाच्च उभय तथात्वमिति अर्थः अग्रिम कृत्यमः भगवन्तं परिक्रम्येति भगवन्तं परिक्रम्य प्रणिपत्यानुमान्य च प्रतिजग्मो प्रमुदिता संसन्तो वैष्णवंस्य पदीक्षिणां नमस्कारम् आज्ञापात्रमेव च आगत्यो तोषभाव च गम्ये स्तोत्रमेव च समागतानां पञ्चाङ्गं तोषलक्षणम् उच्यते यथा गति कार्ये प्रसङ्गं वारेदिति प्रतिजग्म आगमनं प्रकारेणेव पुनर्गता इत्यर्थः बहिर्दर्शनाच्च अधिकत्वाच्च प्रकर्षेन्मुदिता वैष्णवे श्रियमिति शान्ति प्रसाद दक्षिणा पूर्वास्मादयमेव विशेष भगवतो निर्गमनं वक्तुं सेवको समाधानमः भगवान् इति भगवान् अनुगावाः यातं मां वैष्णवमस्तु सं ब्रह्मतेज समर्थो अपि हन्तुं न इच्छे मतं न मे अनुरोधे तो अनुगावेति च तेषां वाक्यविश्वासे कारणं भगवान् इति यातमिति आज्ञा शापेन गमनाभावार्थम् अनेनतयो स्वधर्मो रक्षित अतएव मा वैष्णव शापेन गमने अपि गमने सति भयं भवति ननु कृते कारणे कथं फलं न भविष्यति आशङ्क्यमाः अस्तु सममिति भवतां कल्याणमस्तु इदानीं सालोक्यं गतायां तु सायुज्यं भविष्यति इत्यर्थः इदानीं लोके केचित् भवन्तो पश्चाताय फलकल्पताम् इति वाक्यम् चरणपदमपि तेषां चरणभावश्च सिद्ध नैकट्यं तु ददामः किं ब्राह्मणम् अनुरोधेनैव क्रियते न इत्याह ब्रह्मतेजोति ब्रह्मस्तं क्षीर दूरीक्रियात् आदिदैविकं ब्रह्मतेज इदं तु आदिभौतिकम् अतः समर्थो अपि तु ब्रह्मतेजो हन्तुम् इच्छति सुष्ठुभियोगित्वात् अतो मम मतं नो इति निश्चये अभिप्रायं तु भगवान् जानति वचनाच्च न कल्पमानो अपि कार्यानुरोधेन कल्पनीय इति तर्हि ब्रह्मशापस्य का गति तत्र मयेति मयि संरम्भ योगेन निस्तीर्य ब्रह्महेलनं प्रत्ययाश्चन्तं निष्कासं मे कालेन अल्पयशा पुनः ब्रह्मशापस्य प्रायश्चित्तं कर्तव्यं प्रायश्चित्तान्तरं हि पुरुष शुद्धेन एव विहितं कर्तव्यं मगधभक्तानां चारत् लौकिकत्वात् प्रायश्चित्तत्वं च नित्यता तु स्मरणस्य प्रथम प्रवृत्तानां यावत् भगवद्या भवन्ति पश्चात् तु पापमेव न उत्पद्यते भगवदीक्षा तु तदुत्पत्ति तस्मरणं न सम्भवति लौकिके तु वधा भावन् भगवत् सायुज्यादि साधकत्व भावे अपि प्रायश्चित्तत्वमस्ति अन्यथा विस्मरणमेव स्यात् एवं गोपिकानां कामोऽपि
ब्रह्मा ही कामेन वाक भयेन शुक्राचार्येण सप्ता कालनेमि प्रभुते ते ही बृहस्पति उरे कृतवन्तः सपौरा आहित्य गमनम भयात् क्षिप्ता इति भयनेव स्मरणं कंसस्य अन्ये च देवा तथा यथा ततः तत्सम्बन्धेन बृहस्पति दुर्वासा प्रभुदिभिः सप्ता इति सम्बन्धे स्नेहादेव स्मरणं याद्वादिनम् एते चत्वारपि शापात् तथा स्मरणेन तत्शापं हित्वा स भगवदीयनेव रूपेण भगवत्पदं प्राप्त तथा अत्रापि अस्तु समेति वाक्यात् भगवत्पद प्राप्ति है भगवती च क्रोध संरंभम योगेन ब्रह्मावद आज्ञा लक्षणम दोषम निरुत्य मे निष्कासम समीपम अति नैकट्यम वा द्वारापेक्षा च अल्पियसा कालेन पुनः प्रतिष्यतमिति क्रोध संबंध सकुलों के अपुरुषार्थत्वाद पुरुषार्थत्वाय च योगपद एवं तयो शांतन मुक्त्वा भगवान यथास्थानम गत इत्यः द्वास्ताविति दास्ताव आदिश्य भगवान विमान सेनुभूषणम सवातिशया लक्ष्म्या युक्तम स्वाधिष्ठमाविशद आदिश्येति वचनाच्च न अन्यथा कारणं समरति भगवता खेदो भविष्यति इति आशंक्यमाह भगवान इति ऐश्वर्य ज्ञान वैराग्याणां खेदनाशकत्वात् ननु एतावता उभो निष्कासितो दुष्टो चेत अन्येऽपि तथा भविष्यन्ति इति तन्निष्कासनमपि कर्तव्यम् अन्यो च द्वारपालको कर्तव्यः तदुभयमपि कृत्वा कथं गृहे गत इति आशंक्यः विमानश्रेणी भूषणमिति विमानानां श्रेणी तासां भूषणम् अलङ्कारं भूतं वैकुण्ठस्थितानि विमानानि अतः विगतो मानव यस्यामिति तदतिरिक्ता सर्वे अभिमानरहिता अतः निर्दुष्ट इत्यर्थः ता एव तत् साधनमपि श्रेणीबद्धं तेषामपि भूषणमिति सर्वथा सदोष एव अन्ये न विनियुक्ता एतो सदोषमिति परं द्वारस्थत्वेऽपि नियुक्तो न तु अन्य प्रतिरोधार्थम मुनीनां वाक्यं तथा निर्णय पुनः तथैव गमन हेतु सर्वातिशया लक्ष्मीति सर्वत्वातिशयाया लक्ष्म्यार्थं कुतत्वात् लक्ष्मीस्त्वं सर्वभावेन अलङ्कार कृतवती अतः स्वातिशयान् शोभया युक्तं भवति स्वकीयं सर्वभूतं च तत्स्थापनमिति न अन्यत्र गमनम् एवं भगवतो गृह प्रवेशम् उक्त्वा तैः अन्यत्र गमनमः तौ इति तौ तु गिर्वाण ऋषभो दूरस्थान् हरिलोकतः कुतस्त्रियो ब्रह्मशापात् अभृतां विगतस्मयो ततः यो निलीय स्थितं व्यावर्तयति तुष्यति तौ हि विचारको भगवत आज्ञा परिपालनादेव निस्तारिति तथा ज्ञाने तु गिर्वाण ऋषभाविति दुस्तरादिति तस्य लोकस्य तरणं दुःखेन आशक्यम् तथापि हरिलोकतः सही सर दुख निवारक तथापि प्रकाशमान लोक अन्यथा अज्ञानमेवेति भाव वैकुंठ स्थितयोर्वा शोभा स्थित्वा सा च ब्रह्मशापाधता अतः तत्र स्थातुमपि न शक्यते तत्र तैः सा धर्म अभावात् किंच विगतस्मयो गर्भयोः अतः एतयोः पूर्वगर्भः अस्ति न तु निर्दिष्टः ततो निष्कासिताविति लोकस्य उपकारित्व खापनार्थं लोकत एव विगतस्मयाविति हेतु मद्भावो निर्मितः एवं तत्कुतोपकारं प्राप्य तौ गतावित्या तदेति तदा विकुट्टदेशनान्तो निपत्यमानयो हाकारो महानासीत् विमानम् अग्रेषु पुत्रक वैकुण्ठदेशनात् तयो निपत्यमानयो असतो तदा हाकार आसीत् अयुक्तं जातमिति विमान अग्रेषु इति तेषां दर्शन योग्यता निरूपिता हाकार वर्णं तयोर्दया सूचकम् अतः एव अत्र प्रतीकारो न कर्तव्य क्लिष्टयोर